ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातिरतरचार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिल श्रुतिसारमेघम् अध्यात्मदीपम् अतितीर्षदां तमोन्दं संसारिणां करुणयाक पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुदस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमो विनशदैर्गायन्ति यं सामगाः। ध्यानावस्थितद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासदां पुरतो मम। भूतेर्महर्भिर्य इमा पुरो विभुः निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं गृहीत भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तावत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ तृतीयोऽध्यायः। मैत्रेय उवाच सदा विद्विषतोरेवं कालो वैद्रियमाणयोः जामादो श्वशुरस्याभि सुमाहानधिचक्रमे यदाभिषिक्तो दशक्स्तु ब्रह्मणा परमेष्टिना प्रजापतीनां सर्वेषाम् आधिपत्ये स्मयोऽभवत्। इष्ट्वा सभाजपेयेन ब्रह्मिष्ठान बुभूयय च बृहस्पतिः सबं नाम समारेभे क्रतूतमम्। तस्मिन् ब्रह्मर्षयः सर्वे देवर्षि पितृदेवताः आसन् कृतस्वस्त्ययान् आस्तलत्पत्न्यश्च समर्त्यग्राः। यदुप्रश्रुत्य नभसि केचराणां प्रजल्पदां सदी दाक्षायणी देवी पितुर्यञ्ज महोत्सवं व्रजन्ती सर्वतोभिज्ञ उपदेववरस्त्रियः विमानयाना सप्रेष्टा निष्कण्ठी सुवाससः दृष्ट्वा स्वनिलयाभ्यासे लोलाक्षीर्मृष्टकुण्डलाः पतिं भूतपतिं देव औत्सुक्त्याब्दभ्यशभाषद। सत्युवाच प्रजापतेस्ते श्वशुरस्य साम्प्रतं निर्यापितो यज्ञमहोत्सवः किल वयं च तत्राभिसराम वामते यद्यर्थितामि विबुधा व्रजन्तिः तस्मिन् भगिन्यो मम भर्तृविश्वसकैर्ध्रुवं गमिष्यन्ति सुहृदृदृक्षभः। अहं च तस्मिन् भवदाभिकामये सहोपनीतं परिबर्हमर्हितुं तत्र स्वश्रुर्मे ननु भर्तृसंविदां मातृश्वस्यु क्लिन्नदियं च मातरं द्रक्ष्ये चिरोल्कण्डमनामहर्षिभिः उन्नीयमानं च मृडाध्वरध्वजं त्वय्येतदाश्चर्यमदात्ममायया विनिर्मितं वादिगुणत्रयात्मकं तदाप्यहं योषिततत्त्वविच्छते दीनादिदृक्षे भवद्वे विवेवक्षितिं पश्य प्रयान्तीरभवाम्ययोषितो अल्पलङ्कृतः कान्तसखावरूदशः व्यासाम्रजद्विषिति कण्ठमण्डितं नभो विमानैः कलहंस पाण्डुभिः
कथं सुताया पितृगेह कौतुकं निशम्य देहः सुरवर्यनेङ्गते अनाहुता अप्यभियति सौहृदं भर्तुर्गुरोर्देह कृतश्च केतनम् तन्मे प्रसीदेदम् अमर्त्यवाञ्छितं कर्तुं भवान् कारुणिको बतार्हति त्वय्यात्मनो अर्धहमर्धभ्रच्चेक्षुषु निरूपितामानुगृहाण याचितः ऋषिरुवाच एवं गिरित्रप्रिययाभिभाषितः प्रत्यभ्यदत्त प्रहसन् सुहृत्प्रियः संस्मारितो मर्मभिदः कुवागिषून् यानाहको विश्वसृजां समक्षदः श्रीभगवानुवाच तयोदितं शोभनमेव शोभने अनाहुदा अप्यभियदि बन्धुषु येद्यदनुल्पादितदोषदृष्टयो बलीयसानात्म्यमदेन मन्युना विद्यादपो वित्तव पूर्वयः कुलैः सदां गुणैः षड्भिरसत्तमेतरैः स्मृतौ हतायां मृदमानदुर्दृशः स्तब्धा न पश्यन्ति हि धाम भूयसां नैतादृशानां स्वजनव्यपेक्षया गृहान् प्रदीयादवस्थितात्मनां येभ्यागतान् वक्रधियाभिचक्षते आरोपितभ्रूभिर्मर्षणाक्षिभिः तदारिभिर्न व्यददशिलीमुखैः शेदेर्दिदाङ्गो हृदयेन दूयतां स्वानां यदा वक्रधियां दुरुक्तिभिर्दिवानिशं तप्यति मर्मताडितः व्यक्तं त्वमुत्कृष्टगदे प्रजापतेः प्रियात्मजानामसि शुभ्रुसम्मदा अदाभिमानं न पितुः प्रपत्स्यसे मदाश्रयात् कः परितप्यते यदः पापच्यमानेन हृदार्तुरेन्द्रियः समृद्धिभिः पूरुषबुद्धिसाक्षिणाम् अकल्प एषा मदिरोडुमञ्जसा पदं परं द्वेष्टि यदासुराहरिं प्रत्युद्गमप्रश्रयणाभिवादनं विधीयते साधुमिदः सुमध्यमे प्राक्नै परस्परै पुरुषाय चेतसा गुहाशयायैव न देहमानिने सत्वं विशुद्धं वसुदेव शब्दिदं यदीयते तत्र पुमानपावृतः सत्त्वे च तस्मिन् भगवान् वासुदेवो ह्यदोक्षजो ने तमसा विधीयते तत्ते निरीक्षो न पितापि देहकृत् अक्षो मम द्वित्तदनुव्रताश्चये यो विश्वशृङ्गज्ञगदं वरोरुमाम् अनागसं दुर्वचसा करोतिरः यदि व्रजिष्यस्यधिकाय मध्वचो भद्रं भवत्या न ततो भविष्यति सम्भावितस्य स्वजनात् पराभवो यदा स सद्यो मरणाय कल्पते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे सतीरुद्रसंवादे तृतीयोऽध्यायः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।